महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्व्यापहं सर्वकामप्रदं निर्ण्यां हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्दबालाकवदनं त्रिनेत्रं कुण्डलोच्बलम्। मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणम्। शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुम्। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभम्। नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभम्। पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितम्। षडक्षस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं। सुन्दरं सावजनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलम्। नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम् अतसीपुष्पसङ्काशं दशवर्णात्मकं विभुम्। जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम्। अङ्कुशं च ददानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणम्। पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजम्। पाशाकुशाभ्यङ्करं धृतटङ्कं नमाम्यहं सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्व्यापहं सर्वकामप्रदं निर्ण्यां हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्दबालाकवदनं त्रिनेत्रं कुण्डलोच्बलम्। मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणम्। शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुम्। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभम्। नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभम्। पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितम्। षडक्षस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं। सुन्दरं सावज्नयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलम्। नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुम्। जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तदारिणम्। अङ्कुशं च ददानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं। पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं। पाशाकुशाभ्यङ्करं दित्टङ्कं नमाम्यहं। सुरासुरगणे सर्वे संसस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वव्यापहं। सर्वकामप्रदं निर्ण्यं हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम्। उद्दबालाकवदनं त्रिनेत्रं कुण्डलोज्ज्वलम्। मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं। पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणं। शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुम्। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभं। नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं। पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं। षडक्षस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं। सुन्दरं सावज्नयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलम्। नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुम्। जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तदारिणम्। अङ्कुशं च ददानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं। पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं। पाशाकुशाभ्यङ्करं दित्टङ्कं नमाम्यहं। सुरासुरगणे सर्वे संसस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वव्यापहं सर्वकामप्रदं निर्ण्यं हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्दबालाकवदनं त्रिनेत्रं कुण्डलोच्बलं मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं सुन्दरं सावजनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तदारिणम् अङ्कुशं च ददानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभ्यङ्करं दितटङ्कं नमाम्यहं सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वव्यापहं सर्वकामप्रदं निर्ण्यं हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्दबालाकवदनं त्रिनेत्रं कुण्डलोच्बलं मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च। राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं सुन्दरं सावज्ञनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तदारिणम् अङ्कुशं च ददानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभ्यङ्करं दित्टङ्कं नमाम्यहं। सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वव्यापहं सर्वकामप्रदं निर्ण्यं हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्दबालाकवदनं त्रिनेत्रं कुण्डलोच्बलं मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं सुन्दरं सावज्ञनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तदारिणम् अङ्कुशं च ददानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभ्यङ्करं दित्टङ्कं नमाम्यहं। सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वव्यापहं। सर्वकामप्रदं निर्ण्यं हनुमत्स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्काशं नानारत्नविभूषितम्। उद्दबालाकवदनं त्रिनेत्रं कुण्डलोच्बलम्। मौञ्जीकौपीनसंयुक्तं हेमयुगोपवीतनं। पिङ्गलाशं महाकायं टङ्कशैलेन्द्रधारिणम्। शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुम्। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्तात्मकमात्मस्थं जपाकुसुमसन्निभं। नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं। पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं। षडक्षस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिभद्रामसुराचितं। सुन्दरं सावज्नयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलम्। नमामि जन्तावन्देयं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुम्। जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम्। अङ्कुशं च ददानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणम्। पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं। पाशाकुशाभ्यङ्करं दित्टङ्कं नमाम्यहं। सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापे प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशय। इतुं मा संहितायाम् आञ्जनेयस्तोत्रम्।